प्रारम्भं करोति वा? अमरकोशः नाम लिङ्गानुशासनं प्रथमं काण्डं नरकवर्गः ध्यान्नारकस्तु नरकानिरयो दुर्गति स्त्रियां तद्भेद शपनावीथि महारौरवरौरवः सङ्घातः कालसूत्रं चेत्याद्यास्तत्त्वास्तु नारकाः प्रेता वैतरणी सिन्धुः स्यादलक्ष्मीस्तु निर्वृतिः इष्टिराजु कारणातु यातनातीव्रवेदना पीडा बाधा विधा दुःखमामनस्यं प्रसूतिजं स्यात्कष्टं कृच्छ्रमाभीलं त्रिष्वेषां वैद्यगामि यत् इति नरकवर्गः अथवारिवर्गः समुद्रोद्भिरकूपारः पारावारः सरित्पतिः उदन्मानुदधिः सिन्धुः सहरस्वान् सागरोर्णवः रत्नाकरो जलनिधिर्याधः पतिरपां पतिः तस्य प्रभेदाः क्षीरोधो लवणादस्तथा परे आपस्त्रीभूम्निवर्वारि शैलं त्वमणञ्जलं पयः कीलालमृतं जीवनं भुवनं वनं कबन्धमुदकं वातः पुष्करं सर्वतोमुखम् अम्बूर्णस्तोर्यपाणीयनीरक्षीराम्बुषम्बरम् मेघपुष्पं गणरसस्त्रिशुद्धे आपमम्ययं भग्रस्तरङ्ग ऊर्मिर्वा स्त्रियां वीचिरथोर्मिषु महत्सुलोल्लकल्लोलौ स्यादवर्तोऽम्भसम्भ्रमः पुनरेकवारं महत्सुलोल्लकल्लोलौ महत्सुल्लोलकल्लोलौ महत्सुल्लोलकल्लोलौ स्यादावर्तोऽम्भसाम्भ्रमः पृशन्ति बिन्दुपृषताः पुमांसो विपृषस्त्रियां चक्राणि पुटभेदाः स्युः भ्रमाश्च जलनिर्गमाः कूलं रोधश्च तीरं च प्रतीरं च तटं त्रिषु पारावारे परार्वासी तीरे पात्रं ततन्त्रं दीपो स्त्रियामन्तरीपं यदन्तर्वारिणस्तटं तोयोचितं तत्पुलिनं सैकतं सिकतामयं निषद्वरस्तु जम्बालः पम्पोऽस्ति शारकर्दमो जलोच्छ्वासाः परिवाहाः कूपकास्तु विदारकाः न्याव्यं त्रिलिङ्गं नौदार्ये स्त्रियां नौस्तरणित्रयः नौस्तरणिस्तरिः नौस्तरणिस्तरिः पुनरेकवारं महत्सुल्लोलकल्लोलौ कल्लोलौ कल्लोलौ स्यादावर्तोऽम्भसाम्भमः पृशन्ति बिन्दुपृषता पुमांसो विपृषस्त्रियां चक्राणि पुटभेदास्युर्भ्रमाश्च जलनिर्गमाः कुलं रोधश्च तीरं च प्रतीरं च तटं स्त्रिषु पारावारे परार्वासि तीरे पात्रं तदन्तरं दीपो स्त्रियामन्तरीपं यदन्तर्वारिणस्तटम् तोयोचितं तत्पुलिनं सैकतं सिकटामयं निषद्वरस्तु जम्भालः पङ्को स्त्रीशार्यकर्मौ जलोच्छ्वासाः परिवाहाः कूपाकास्तु विदारकाः नाव्यं त्रिलिङ्गं नौतारी स्त्रियां नौस्तरणिस्त्रिः कथा अस्ति वा? नास्ति वा? अस्तु, समापयतु। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः। अस्तु, श्वः करिष्यामः। Class today, tomorrow?